इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुनीतत्रिपाठी। आदौ मुख्यवार्ताः। जम्मूकश्मीरे तृतीयान्तिमचरणाय विधानसभा निर्वाचनाय श्वः मतदानं भविष्यति। राष्ट्रपतिना प्रोक्तं यत् विधिव्यवस्थे न केवलं शासनस्य आधारशिले स्तः अपितु एते आधुनिकराज्यस्य आधाररूपेण स्थीयेते। जमैकादेशस्य प्रधानमन्त्री एण्ड्रू होलनेस भारतस्य चतुर्दिवसीयायां यात्रायां नवदिल्लीं प्राप्तवान्। प्रतिष्ठिताभिनेता मिथुन चक्रवर्ती आगामि मासे 70तमे राष्ट्रिय चलच्चित्र पुरस्कार समारोहे दादासाहेब फाल्के पुरस्कारेण सम्मानितो भविष्यति। अपि च बिहारे कोसी गण्डक जलावरोधात् त्यक्तेन जलेन अद्य अनेकेष् बिहारस्य क्षेत्रेष् जलं प्रविष्टम्। राष्ट्रिय आपत्मोचन दलस्य 6 अतिरिक्त दलानि आनीतानि सन्ति। अथ वार्ताः विस्तरेण। जम्मूकश्मीरे तृतीयान्तिमचरणाय विधानसभा निर्वाचनाय श्वः मतदानं भविष्यति। सुचारुरीत्या शान्तिपूर्णतया घटनां विनैव च मतदानस्य कृते विस्तृत सुरक्षाव्यवस्था कृतास्ति। अस्मिन् चरणे 7 मण्डलानां 40 विधानसभाक्षेत्राणि निर्वाचनसमराङ्गणे सन्ति, येष् 16 कश्मीरमण्डले 24 जम्मूक्षेत्रे च सन्ति। अस्मिन् चरणे 15,400 अभ्यर्थिनां भाग्यस्य निर्णयः 39 लक्षाधिकाः मतदातारः करिष्यन्ति। मतदानं प्रातः 7 वादनादारभ्य सायं 6 वादनं यावत् भविष्यति। मतगणना हरियाणा राज्येन सहैव अक्टूबर मासस्य 8 दिनाङ्के भविष्यति। त्रयोविंशत्युत्तर-2000तमस्य सत्रस्य भारतीय आरक्षि सेवायाः परिवीक्षाधीनानाम् एकेन समूहेन अद्य राष्ट्रपतिभवने राष्ट्रपतिना द्रौपदी मुर्मू वर्यया सह मेलनं कृतमस्ति। परिवीक्षाधीनान् सम्बोधयन्त्या राष्ट्रपतिना मुर्मू वर्यया प्रोक्तं यत् विभिन्नाखिल भारतीय सेवास् भारतीयारक्षि सेवायाः स्वकीयम् अद्वितीयं महत्वं वर्तते। राष्ट्रपतिना प्रोक्तं यत् विधिव्यवस्थे न केवलं शासनस्य आधारशिले स्तः अपितु एते आधुनिकराज्यस्य आधाररूपेण स्थीयेते। मुर्मूवर्यया प्रोक्तं यत् आगामि वर्षेष् भारतं नवोन्नतिं यावत् गन्तुं लक्ष्यं कामयति। तस्मिन् समये भारतीय आरक्षि सेवा अधिकारिणां भूमिका इतोऽपि महत्वपूर्णा भविष्यति। जमैकादेशस्य प्रधानमन्त्री एण्ड्रू होलनेस भारतस्य चतुर्दिवसीयायां यात्रायां नवदिल्लीं प्राप्तवान्। जमैकादेशस्य प्रधानमन्त्र्याः भारतस्य एषा प्रथमा द्वैपाक्षिक यात्रा अस्ति। प्रधानमन्त्री नरेन्द्रमोदी जमैकादेशस्य प्रधानमन्त्री च अनेकवारं मिलितवन्तौ। द्वावेव नेतारौ श्वः प्रतिनिधिस्तरीयां वार्तां करिष्यतः। द्विपक्षीय सहयोगं वर्धयितुं MOU इति अनेकानि सन्धिपत्राणि हस्ताक्षरितानि भवितुमर्हन्ति। प्रधानमन्त्री एण्ड्रू होलनेस राष्ट्रपतिना द्रौपदी मुर्मू वर्यया उपराष्ट्रपतिना जगदीप धनखड़ेन च सह अन्यैः गणमान्यैः सह सम्मिल्य व्यापारोद्योगनेतृभिः सह संवादं करिष्यति। अवधेयं यत् भारत जमैका देशयोः दृढः ऐतिहासिकः सांस्कृतिकः च सम्बन्धः अस्ति, यः तेषां संयुक्त औपनिवेशिक भूतकालस्य लोकतन्त्रस्य स्वातन्त्र्यस्य च मूल्यानां क्रिकेट क्रीडायाम् उत्साहस्य च प्रतिबिम्बं द्योतयति। इयं यात्रा द्वैपाक्षिक बन्धान् सुदृढं करिष्यति, आर्थिक सहयोगं वर्धयिष्यति तथा च जमैका भारतयोः मध्ये दीर्घकालीन सम्बन्धं सुदृढं करिष्यति इति अपेक्ष्यते। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति।
प्रतिष्ठिताभिनेता मिथुन चक्रवर्ती आगामि मासे 70तमे राष्ट्रिय चलचित्र पुरस्कार समारोहे दादा साहेब फाल्के पुरस्कारेण सम्मानितो भविष्यति। सूचना प्रसारण मन्त्री अश्विनी वैष्णवः एकस्मिन् सामाजिक सन्देश पटले इमां घोषणां कुर्वन् प्रोक्तवान् यत् कोलकाता नगरादारभ्य चलचित्राणाम् उन्नत शिखरं यावत् मिथुनदा इत्यस्य उल्लेखनीया चलचित्र यात्रा समाजं प्रेरयति। सः प्रोक्तवान् यत् दादा साहेब फाल्के चयन समित्या भारतीय चलचित्र जगति तस्य लब्ध प्रतिष्ठित योगदानाय श्रीचक्रवर्ती वर्याय भारतीय चलचित्रस्य एषः पुरस्कारः प्रदातुं निर्णयः स्वीकृतः अस्ति। प्रधानमन्त्री नरेन्द्र मोदी मिथुन चक्रवर्तिने दादा साहेब फाल्के पुरस्कारेण सम्मानितं भवितुं वर्धापनं प्रायच्छत्। एकस्मिन् सार्वजनिक सन्देशमाध्यमेन श्रीमोदी प्रोक्तवान् तेन इदं विज्ञाय प्रसन्नता अनुभूयते यत् मिथुन चक्रवर्ती प्रतिष्ठितेन फाल्के पुरस्कारेण सम्मानितः कृतः अस्ति। बिहारे कोसी गण्डक जलावरोधात् त्यक्तेन जलेन अद्य अनेकेष् बिहारस्य क्षेत्रेष् जलं प्रविष्टम्। पश्चिमी चम्पारण, पूर्वी चम्पारण, गोपालगंज, सुपौल, मधुबनी, सहरसा, सीतामढ़ी, सियोरहादी समेत्य राज्यस्य 16 मण्डलानि जलाप्लवेन प्रभावितानि जातानि। अस्माकं संवाददात्रा ज्ञापितवान् यत् पश्चिम चम्पारण, सीतामढ़ी, दरभंगा, सियोहर इत्येतेष् केचन ग्रामाः तटबन्धभंगस्य अनन्तरं आकस्मिकरूपेण जलागमनेन जलमग्नाः सन्ति। राज्ये जलप्रलयस्य भयावह स्थितिं दृष्ट्वा रांची वाराणसीभ्यां च राष्ट्रिय आपत्मोचन दलस्य 6 अतिरिक्तदलानि आनीतानि सन्ति। जलाप्लव प्रभावित क्षेत्रेष् उद्धारकार्याणि तीव्रगत्या प्रचलन्ति। जलाप्लवस्य अनन्तरं विस्थापिताः जलाप्लव पीडिताः सामुदायिक पाकशालासु भोजनं प्राप्नुवन्ति। राष्ट्रपतिना द्रौपदी मुर्मू वर्यया अद्य सायं नवदिल्ल्याम् अटल बिहारी वाजपेयी आयुर्विज्ञान संस्थानस्य डॉ राम मनोहर लोहिया चिकित्सालयस्य च 10मं दीक्षान्त समारोहं सम्बोधितवती। स्वकीये सम्बोधने तया प्रोक्तं यत् सर्वैः इदं ध्यातव्यं यत् चिकित्सकाः रुग्णानां जीवनरक्षणे यथासम्भवम् उपायान् कुर्वन्तीति। परञ्च तथापि काप्यप्रिया घटना भवेत् तदा चिकित्सकैः चिकित्सालयस्य कर्मचारिभिश्च सह दुर्व्यवहारः न भवितव्यः। सः प्रोक्तवती यत् क्रोधिताः भूत्वा यदा कदाचित् रुग्णानां परिजनाः स्वास्थ्यकर्मिभिः सह दुर्व्यवहारं कुर्वन्ति तेषाम् एतादृशः व्यवहारः सर्वथा निन्दनीयः अस्ति। कई बार आवेश में आकर मरीजों के परिवारजन हेल्थ केयर प्रोफेशनल्स के साथ दुर्व्यवहार कर देते हैं। ये गलत है, सर्वथा निंदनीय है। सभी को ये बात समझनी चाहिए कि डॉक्टर मरीज की जान बचाने के लिए सारे उपाय करते हैं, लेकिन फिर भी यदि कोई अप्रिय घटना हो जाती है, इसके लिए डॉक्टर या अस्पताल के कर्मचारियों के साथ दुर्व्यवहार नहीं करना चाहिए। कोई भी डॉक्टर अपने मरीज का अहित नहीं चाहते, लेकिन कई बार विज्ञान में भी सारे समाधान उपलब्ध नहीं होते। अस्मिन् अवसरे केन्द्रीय स्वास्थ्य मन्त्री जेपी नड्डा वर्यं समेत्य अन्ये गणमान्यजनाः अपि उपस्थिताः आसन्। केन्द्रीयान्वेषण विभागेन वैश्विक स्तरे पीडितानां वञ्चन प्रकरणम् अधिकृत्य विविधि प्रवञ्चन गतिविधिष् सम्मिलिताः अत्यधिक संगठितस्य आन्तर्जालिकापराधस्य 26 संख्यारकाः प्रमुखारोपिणः निगडिताः सन्ति। केन्द्रीयान्वेषण विभागेन प्रवर्तमानस्य चक्र तृतीयम् इत्यभियानस्य अन्तर्गतम् एकं प्रमुखं प्रौद्योगिकापराधन्तर्जालं विनष्टुं 32 स्थानेष् अन्वेषणानन्तरम् एते आरोपिणः निगडिताः। केन्द्रीयान्वेषण विभागेन अन्तर्जालमाध्यमेन आपराधिक गतिविधिष् पीडितानां प्रवञ्चनायां च प्रयुञ्जमाणानि विविधानि विद्युच्चालितोपकरणानि यथा मोबाइल, लैपटॉप, वित्तीय सूचनाः, सञ्चारसूचिः चेत्यादिभिः सह 50-उत्तर 900 सामाग्र्यः अपि निगडिताः इति वार्ताः।